एकादश स्कंदः अथ नवमोऽध्यायः। 9th chapter रागं कल्याणी। ब्राह्मण उवाच परिग्रहो हि दुःखाय यद्यत् प्रियतमं नृणागाः अनन्तं सुखमाप्नोति तद्विद्वान् यस्तु अकिञ्चनः कामिशं कुररं जग्नुः बलिनो ये निरामिषाः तदा विषं परित्यज्य स सुखं समविन्दत अमे मानावमानोऽस्तो न चिन्ता गेहमुत्रिणाम् आत्मक्रीड आत्परतिः विचरामीह बालवत् द्वावेव चिन्तया मुक्तो परमानन्द आप्लुतो यो विमुक्तो जिरोबाजो यो गुणेभ्यः परं गतः क्वचित् कुमारी तु आत्मानं गृणानान् गृहमागतान् स्वयं तानर्हयामास क्वापि यातेषु बन्धुषु तेषामव्यवहारार्थं शालीन्द्रहसि पार्थिव अवग्नन्त्याः प्रकोष्ठस्थाः चक्रुशङ्कास्वनं महत् सा तज्जुगुप्सितं मत्वा महती व्रीडिता पितः पवञ्जैकैकशङ्कान् द्वौ द्वौपान्यो रतेशयत् द्वयोरप्यभूद्घोषो यवग्नन्त्याः स्पशङ्कयोः तत्रापि एकं निरभिदे कस्मान्नाभवद्ध्वनिः अन्वशिक्षमिमं तस्या उपदेशमरिन्दम लोकान् अनुसरन्नेतान् लोकतत्त्वविवित्तया पासे बहूनां कलहो भवेद्वा द्वयोरपि एकवे एक एव चरेतस्मात् कुमार्या इव कङ्कणः मनये कत्र संयुज्यादितश्वासु जितासनः वैराग्याभ्यासयोगेन ध्रियमाणं मतन्द्रितः यस्मिन्मनो लब्धपदं यदेतच्छनैः शनैः भुञ्जति कर्मरेणून् सत्त्वेन वृद्धेन रजस्तमश्च विधूय निर्वाणोपैत्य निन्दनम् तदैवम् आत्मनि अवरुद्धचित्तो न वेद किञ्चित् बहिरन्तरं वा एतेषु कारो नृपतिं व्रजन्तं निशौगतात्मा न ददर्श पार्श्वे एकचार्यनिकेतस्यादय प्रमत्तो गुहाशयः अलक्ष्यमाण आचार्ये ये मुनिरेकोऽल्पभाषणः गृहारम्भोऽपि दुःखाय विफलः चाब्रुवात्मनः सर्पः परकृतं वेश्म प्रविश्य सुखमेदते एको नारायणो देवः पूर्वसिष्ठं स्वमायया संहृत्य कालकलया कल्पान्त इदमीश्वरः एक एव अद्वितीयो भूत् आत्माधारोऽखिलाश्रयः कालेन आत्मानुभावेन साम्यं नीतासु शक्तिषु तत्त्वादिषु आदिपुरुषः प्रधानपुरुषेश्वरः परावराणां परमः अस्ते कैवल्यसंकितः केवलानुभवानन्दसन्दोहो निरुपाधिकः केवलात्मानुभावेन सुमायां त्रिगुणात्मिकां संक्षोभयन् श्रुत्यादौ तया सूत्रमरिन्दम तामाहुः त्रिगुणव्यक्तिं सृजन्ति विश्वतो मुखम् यस्मिन् रोदमिदं विश्वं येन संसरति पुमान् यतोर्ननाभिः हृदयादूर्णां सन्तत्य वक्तृतः तया विहृत्य भूयस्तां ग्रसत्येव महेश्वरः यत्र यत्र मनो देहि दारगे सकलं धिया स्नेहाद्वेषाद्भयाद्वापि याति तत्तत्स्वरूपतः कीटस्वेषस्तुतं ध्यायन् कुव्यां तेन प्रवेशितः याति सत्सात्पतां राजन् पूर्वरूपम् असत्यजन् एवं गुरुभ्य एतेभ्य एषा मे शिक्षिता मतिः स्वात्मा उपशिक्षितां बुद्धिं शृणु मे वदतः प्रभो देहो गुरुर्मम विरक्ति विवेकहेतुः बिभ्रत्स सत्त्वनिधनं सततार्युतर्कम् तत्त्वान्यनेन विमृशामि यथा तथापि पारक्यमित्यवसितो विचरामि असङ्गः जायात् प्रजार्तर्षधृत्य गृहाप्तवर्गान् पुष्टान् यत्प्रियचिकीर्षुतया वितन्वन् स्वान्ते सकृच्छमवरुद्धधनः सदेहः सृष्ट्वा सरीशमवसीदति वृक्षधर्मा जिह्वैकतो जिह्वैकतो अमुम् अपकर्षति कर्हि कर्षा शिष्टोऽन्यदस्पगुदरं श्रवणं कुतश्चित् प्राणोऽन्यदश्च फलदृक् क्वच कर्मशक्तिः भक्त्यः सपत्न्यैव गेहपतिं लुनन्ते सृष्ट्वा पुराणि विविधानि अजयात्मशक्त्या वृक्षान् सरीसृपशून् ककदंशमत्स्यान् तैस्तैरतुष्टहृदयः पुरुषं विदाय ब्रह्मावलोकदर्शनं मुदमापदेवः लब्ध्वा सुदुर्लभमिदं बहु सम्भवान्ते मानुष्यमर्तदम् अनित्यमपीह धीरः तूर्णं यतेतनपदे तद् अनुमृत्यु यावत् निःश्रेयसाय विषयः खलु सर्वतः स्यात् एवं सञ्जात वैराग्यो विज्ञानालोकात्मनि
विचरामि महीमेतां मुक्तसङ्गः अनहं कृतिः न हि एकस्मात् गुरोज्ञानं सुस्थिरं स्यात् पुष्कलम् ब्रह्मेतद् अद्वितीयं वै गीयते बहुदर्शिभिः श्रीभगवानुवाच इत्युक्त्वा स यदुं विप्रः समामन्त्य गभीरधीः वन्दितः अभ्यर्थितो राज्ञाय प्रीतो यथागतम् अवधूतवचः श्रुत्वा पूर्वेषां न स पूर्वजः सर्वसङ्गविनिर्मुक्तः समचित्तो बभूवः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे नवमोऽध्यायः। श्री अरये नमः, श्री अरये नमः, श्री अरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।